मनो गेहे मोहो भवतिमिरपूर्णे मम मुहुः दरिद्राणि कुर्वन् दिनकरसहस्राणि किरणैः विधत्तां कामाक्षी प्रसृमरतमो वञ्चनचणः क्षणार्धं सान्निध्यं चरणमणिदीपो जननि ते कवीनां चेतोवत् नखररुचिसम्पर्कि विभुतश्रवन्ती श्रोतोवत् पटुमुखरितं हंसकरवैः दिनारम्भश्रीवन्नियतमरुणच्छाय सुभगं मदन्तः कामाक्ष्याः स्फुरतु पदपङ्केरुहयुगं सता किं सम्पर्कात् प्रकृतिकठिनैः नाकिमुकुटैः तटैः निहाराद्रेः अधिकमणुना योगिमनसा विभिन्ते सम्मोहं शिशिरयति भक्तानपि दृशाम् अदृश्यं कामाक्षी प्रकटयति ते पादयुगलम् पवित्र्याभ्यामम्ब प्रकृतिमृदुलाभ्यां तव शिवे पदाभ्यां कामाक्षी प्रसभमभिभूतैः सचकितैः प्रवालैः अम्बोजैः अपि च वनवासव्रतदशाः सदैवारभ्यन्ते परिचरितनानाद्विजगणैः चिरादृश्या हंसैः कथमपि सदा हंससुलभं निरस्यन्ति जाड्यं नियतजडमध्यैकशरणम् अदोषव्यासङ्का सततमपि दोषाप्तिमलिनं पयोजं कामाक्ष्याः परिहसति पादाब्जयुगली सुराणाम् आनन्द प्रपलनतया मण्डनतया नखेन्दुज्योत्स्नाभिः विसृमरतमः घण्टनतया पयोजश्रीदेश्व व्रतरततया त्वच्छरणयोः विलासः कामाक्षी प्रकटयति नैशाकरदशां सितिम्ना कान्तीनां नखरजनुषां पादनलिनच्छवीनां शोणिम्ना तव जननि कामाक्षि नमने लभन्ते मन्दार ग्रथितनवबन्धूककुसुमस्रजां सामीचीन्यं सुरपुरपुरन्ध्रीकचभराः स्फुरन्मध्ये शुद्धे नखकिरणदुग्धाब्धिपयसां वहन्नब्जं चक्रं दरमपि च लेखात्मकतया श्रितो मात्स्यं रूपं श्रियमपि दधानो निरुपमां त्रिधामा कामाक्ष्याः पदनलिननामा विजयते नखश्रीसन्नद्ध स्तपकनिचितः स्वैश्च किरणैः पिशङ्गैः कामाक्षी प्रकटितलसत्पल्लवरुचिः सतां गम्यः शङ्के सकलफलदाता सुरतरुः त्वदीयः पादोऽयं तुहिनगिरिराजन्यतनये वषट्कुर्वन्माञ्जीरजकलकलैः कर्मलहरी हहीं श्रीप्रोतण्डं ज्वलति परमज्ञानदहने महीयान् कामाक्षी स्फुटमहसि जोहोति सुधियां मनोवेद्यां मातः तव चरणयज्वा गिरिसुते महामन्त्रं किञ्चित् मणिकटकनादै मृदुजपन् क्षिपन् दिक्षु स्वच्छं नखरुचिमयं भास्मनरजः नतानां कामाक्षी प्रकृतिपटुरुच्चाट्य ममता पिशाचीं पादोऽयं प्रकटयति ते मान्त्रिकदशाम् उदीते बोधेन्दौ तमसि नितरां जग्मुषि द्रशाम् न दरिद्रां कामाक्षी
प्रकटमनुरागं विदधति सितेनाच्छाद्याङ्गं नखरुचिपटेनाङ्घ्रियुगळी पुरन्ध्रीते मातः स्वयमभिसरत्येव हृदयं दिनारम्भः सम्पत् नलिनविपिनानाम् अभिनवः विकासो वासन्तः सुखविपिकलोकस्य नियतः प्रदोषः कामाक्षी प्रकटपरमज्ञानशशिनः चकास्ति त्वत्पाद स्मरणमहिमा शैलतनये धृतच्छायं नित्यं सरसिरुहमैत्रीपरिचितं निधानं दीप्तीनां निखिलजगतां बोधजनकं मुमुक्षूणां मार्गप्रथनपटुकामाक्षि पदवीं पदं ते पादङ्कीं परिकलयते पर्वतसुते शनैस्तीर्त्वा मोहाम्बुधिमथ समारोढुमनसः क्रमात् कैवल्याख्यां सुकृतिसुलभां सौधवलभीं लभन्ते निःश्रेणीमिव झटिति कामाक्षि चरणं पुरश्चर्याभिस्ते पुरमथनसीमन्तिनि जनाः प्रचण्डार्तिक्षोभ प्रमथनकृते प्राधिबसरित्प्रवाह प्रोदण्डी करणजलदाय प्रणमतां प्रदीपाय प्रौढे भवतमसि कामाक्षि चरणप्रसादौन्मुख्याय स्पृहयति जनोऽयं जननि ते मरुद्भिः संसेव्या सततमपि चाञ्चल्यरहिता सदारुण्यं यान्ति परिणतिदरिद्राण सुषमा गुणोत्कर्षान् मञ्जीरक कलकलैः तर्जनपटुः प्रवालं कामाक्ष्याः परिहसति पादाब्जयुगळी जगद्रक्षादक्षा जलतरुचिशिक्षापटुतरा सुरैर्नम्या रम्या सततमभिगम्या बुधजनैः द्वयी लीलालोला श्रुतिषु सुरपालादिमुकुटितटी सीमाधामा तव जननि कामाक्षि पदयोः गिरां दूरौ चोरौ जडिमतिमिराणां कृतजगत्परित्राणौ शोणौ मुनिहृदयलीलैकनिपुणौ नखैस्मेरौ सारौ निगमवचसां खण्डितभवग्रहोन्मादौ पादौ तव जननि कामाक्षि कलये अविश्रान्तं पङ्कं यदभिकलयन् यावकमयं निरस्यन् कामाक्षि प्रणमनजुषां पङ्कमखिलं तुलाकोटिद्वन्द्वं दददबि च गच्छन्नतुलतां गिरां मार्गं पादो गिरिवरसुते लङ्घयति ते प्रवालं संव्रीलं विपिनविवरे वेपयति या सुरल्लीलं बालातपम् अधिकबालं वदति या रुचिं सान्ध्यां वन्ध्यां विरचयति या वर्धयतु सा शिवं मे कामाक्ष्याः पदनलिनपाटल्यलहरी किरञ्ज्योत्स्नारीतिं नखमुखरुचाहं समनसां वितन्वानः प्रीतिं विकचदरुणाम्भोरुहरुचिः प्रकाशः श्रीपादः तव जननि कामाक्षि तनुते शरत्कालप्रौढिं शशिशकलचूड प्रियतमे नखाङ्कुरस्मेरद्युति विमलगङ्गाम्भसि सुखं कृतस्नानं ज्ञानामृतम् अमलमास्वाद्य नियतम् उदञ्चन्माञ्जीर स्फुरणमणिदीपे मम मनः मनोज्ञे कामाक्ष्याः चरणमणिहर्म्ये विहरतां
भवाम्भोधौ नौकां जडिमविपिने पावकशिखा प्रणम्रेन्द्रादीनाम् अधिमुकुटमुत्तं सकलिकां जगत्तापज्योत्स्नामकृतकवचः पञ्जरपुटे शुकस्त्रीं कामाक्ष्याः मनसि कलये पादयुगळीं परात्मप्राकाश्य प्रतिफलनचुञ्चुः प्रणमतां मनोज्ञस्त्वत्पादो मणिमुकुरमुद्रां कलयते यदीयां कामाक्षीं प्रकृतिमसृणाशोधकदशां विधातुं चेष्टन्ते वलरिपुवधूटी कजभराः।